हरये नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। कृष्णं वन्दे मन्थपाशधरं दिव्यार्भकाकृतिं शिखाबन्धत्रयोपेतं भैष्मीमध्वकरार्चितं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। येनाहमिह दुर्मार्गात् उद्धृत्याभिनिवेशितः सम्यक् श्री वैष्णवे मार्गे पूर्णप्रज्ञं नमामि तम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वविघ्नप्रशमनं सर्वसिद्धिकरं परं सर्वजीवप्रणेतारं वन्दे विजयदं हरिं लक्ष्मीनारायणं वन्दे तद्भक्तप्रवरो हि यः श्रीमदानन्दतीर्थाख्यो गुरुस्त्वञ्च नमाम्यहम्। वेदे रामायणे चैव पुराणे भारते तथा आदावन्ते च मध्ये च विष्णुः सर्वत्र गीयते। रमापतिं पूर्णगुणं मुकुन्दं व्यासं च विज्ञानसहस्रभानुं पूर्णप्रबोधं च सुतत्वदीपं क्रमाद्गुरुंश्च प्रणमामि मूर्ध्ना। वेदान्त सूत्रस्य कृते बहूनि भाष्याणि अस्माकं भारतदेशे प्रचलितानि वर्तन्ते। तत्रापि द्वैतमते मध्वाचार्यैः द्वैतभाष्यम् आनन्दतीर्थभाष्यं लिखितमस्ति। तदनन्तरं तदनुसृत्य चैतन्यवतनमपि अनुसृत्य श्रीमद्बलदेव गौडीय वेदांताचार्य श्रीमद्बलदेव विद्याभूषण महाभागेन आचार्यवरेण गोविंदभाष्यं विलिखितं वर्तते। अनेनैव आचार्येण सूक्ष्मा इति काचित् टीका अपि संस्कृतभाषायां टीकापि लिखिता वर्तते। तस्याः टीकायाः हिंदी भाषायाम् अस्माकम् अनुवादः इदानीम् उपलभ्यते। इदानीं गौडीय वेदांत प्रकाशनद्वारा पुनः श्रीमद् भक्ति प्रज्ञान केशव गोस्वामी महाराज के अनुग्रहीत श्री श्री भक्ति वेदांत नारायण गोस्वामी महाराज द्वारा संपादितमस्ति एतत् पुस्तकं। तत्र पुनः गोविंदतोषिणी वृत्तिः इति काचित् वृत्तिरपि वर्तते। एवञ्च ब्रह्मसूत्राणि वर्तन्ते। ब्रह्मसूत्राणां पुनः भाष्यं पुनः श्रीमद्बलदेव विद्याभूषणेन आचार्यवरेण भाष्यं विलिखितम्। भाष्यस्य पुनः टीका पुनः श्रीमद्बलदेव विद्याभूषण आचार्यवरेणैव टीका अपि कृता वर्तते। तस्याः टीकायाः हिंदी भाषायां पुनः अस्माकम् अनुवादः उपलभ्यते। इदानीं काचित् गोविंदतोषिणी वृत्तिः इति अल्पीया काचित् वृत्तिः अपि अस्माकम् उपलभ्यते। अतः सूत्राणि अधिकृत्य सूत्रं नाम किम् इति सर्वेषु शास्त्रेषु एतत् सर्वमपि उक्तमस्ति। अल्पाक्षरमसन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यञ्च सूत्रं सूत्रविदो विदुः इति सूत्रस्य लक्षणं लिखितम्। अनन्तरं पुनः सूत्रस्य यद् भाष्यं भवितुमर्हति तद्भाष्यस्यापि किञ्चित् लक्षणं भवितुमर्हति। भाष्यस्यापि लक्षणं वर्तते।
तेन लक्षणेन अस्माकम् इदं भाष्यम् इति व्यवहर्तुं शक्यते। अतः भाष्यस्य लक्षणं यद्वर्तते तत् सर्वत्र भाष्ये भवेत्। सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः सपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति भाष्यस्य लक्षणम् अपि उक्तम्। एवञ्च सूत्रार्थो वर्ण्यते यत्र पदैः सूत्रानुसारिभिः सपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति सूत्रार्थस्य भाष्ये विवरणं भवेत्, विवृतिः भवेत्। पदैः सूत्रानुसारिभिः पदैः एव सूक्ष्मरूपेण विवरणम् आवश्यकम् इत्युच्यते। अनन्तरं पुनः यत् भाष्ये वाक्यानि विरचितानि वर्तन्ते तेषां वाक्यानां पुनः विवरणमपि तत्रैव अस्माकं तेनैव भाष्यकारेण लेखनीयं भवति। सपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति अस्य भाष्यम् इति कथयन्ति। अतः भाष्यं सर्वैः भाष्यं रचयितुं नैव शक्यते। भाष्यस्य यल्लक्षणं वर्तते तदनुसृत्य अस्माभिः भाष्यं करणीयं भवति। अनन्तरं पुनः गोविन्दभाष्यम् इति यद्वर्तते तद्भाष्ये एतत् सर्वम् अपि लक्षणं वर्तते इति टीकायां भाष्यकारेणैव तस्य सर्वस्यापि समर्थनं कृतं वर्तते। अनन्तरं बलदेवविद्याभूषणः यत् कार्यम् अकरोत् तस्य पुनः बहुषु स्थलेषु तस्य पुनः प्रशंसनमपि अस्माकम् उपलभ्यते। अतः उत्तरत्र एकत्र एवं वर्तते, श्रीमध्वभाष्यस्य तथा चैतन्यसम्प्रदायस्य संरक्षको वर्तते अयं बलदेवविद्याभूषणमहाचार्यः इति वर्तते। अतः सः तस्य अतीव प्रशंसनं तत्र तत्र अस्माकम् उपलभ्यते। इदानीं पुनः गोविन्दभाष्ये यदुक्तं तदधिकृत्यैव किञ्चिदिव मया अत्र प्रस्तूयते। इदानीं गोविन्दभाष्यम् एवं वर्तते। आरम्भे मङ्गलाचरणम् आवश्यकं भवति। अतः सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं तमचिन्तयं हेतुमदोषं नमस्यामः इति वर्तते। अत्र श्रीमद्बलदेवविद्याभूषण प्रभुः निर्विघ्नपरिसमाप्त्यर्थं मङ्गलाचरणं कृतवान्। नमस्कारात्मकं मङ्गलाचरणम् इदं मङ्गलाचरणम् आशीर्नमस्क्रिया वस्तुनिर्देशो वापि तन्मुखम् इति वर्तते। त्रिविधं मङ्गलाचरणं भवति। आशीर्वादरूपं भवति, नमस्काररूपं भवति, वस्तुनिर्देशात्मकं मङ्गलाचरणमपि भवति। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधीयवगाह्य स्थितः पृथिव्या इव मानदण्डः इत्यादि कुमारसम्भव पद्येषु वस्तुनिर्देशात्मकं मङ्गलाचरणं कालिदासेन कृतम्। अन्यत्र सर्वत्र अस्माकं पुनः नमस्कारात्मकं मङ्गलाचरणम् अथवा आशीर्वादयाचनात्मकं मङ्गलाचरणम्, आशीर्वाददानात्मकं मङ्गलाचरणम् उपलभ्यते अस्माकम्। अतः गोविन्दभाष्ये पुनः आचार्य बलदेव विद्याभूषण महोदयेन सत्यं ज्ञानमनन्तं ब्रह्म शिवादिस्तुतं भजद्रूपं गोविन्दं तमचिन्तयं हेतुमदोषं नमस्यामः इति वर्तते।
गोविन्दस्यैव प्रणामः अत्र क्रियते। अत एव गोविन्दभाष्यम् इति नाम प्रदत्तम्। आरम्भे मङ्गलाचरणे गोविन्दस्यैव नमस्कारः अत्र कृतः वर्तते। कीदृशः सः गोविन्दः? सत्यं ज्ञानम् अनन्तं ब्रह्म। गोविन्दः एव अस्मन्मते ब्रह्म वर्तते। सः सत्यस्वरूपः, ज्ञानस्वरूपः, अनन्तस्वरूपः, अपि च सत्य ज्ञान अनन्तादि अनन्तगुण उपेतः। सकलगुण उपेतत्वं, सकलगुणैः परिपूर्णः अयं महाविष्णुः, स एव गोविन्दः। अतः सः गोविन्दः सत्यज्ञानादिगुणपूर्णवान्, अनन्तकल्याण अनवद्य परिपूर्णः, गुणगणपरिपूर्णः वर्तते अयं भगवान् विष्णुः इत्येव वक्तव्यं भवति समन्वयाध्याये। चत्वारः ब्रह्मसूत्रस्य चत्वारः अध्यायाः भवन्ति। समन्वयाध्यायः, अविरोधाध्यायः, साधनाध्यायः, फलाध्यायः इति अन्तिमः। समन्वयाध्याये किं क्रियते? विष्णु सकलगुणानां समन्वयः क्रियते। अत एव आरम्भे भगवतः सकलगुणपरिपूर्णत्वं प्रतिपादनीयम्। अतः अत्र गोविन्दभाष्ये भाष्यकारेण सत्यं ज्ञानमनन्तं ब्रह्म, ब्रह्म वर्तते, अथातो ब्रह्म जिज्ञासा, ओम अथातो ब्रह्म जिज्ञासा इति प्रथमं सूत्रम्। अथ अधिकारप्राप्त्यनन्तरम् अतः मोक्षाख्यप्रयोजनसद्भावात् सिद्धे व्युत्पत्तिसद्भावात् इत्यादि बहवः अर्थाः सन्ति। अतः ब्रह्म जिज्ञासा कर्तव्या, ब्रह्मणः जिज्ञासा कर्तव्या। जिज्ञासा नाम ज्ञातुम् इच्छा, इच्छायाः विधेयत्वं नास्ति। एवम् इच्छा भवता करणीया इति यङ्कमपि उद्दिश्य अस्माभिः परं प्रति इच्छां विधातुं न शक्यते। रागादेव इच्छा कदा भवति? साक्षात् रजोगुणात् इच्छा साक्षात् आविर्भवति। यङ्कमपि पुरुषं स्वीकृत्य इदानीम् आम्रफलस्य खादने तव इच्छा भवतु इति इच्छां विधातुं नैव शक्यते। इच्छायाः अविधेयत्वात्। इच्छा स्वतः आगच्छति, रागतः इच्छा आगच्छति। यदि अस्माकं मनसि तद्विषये प्रीतिर्वर्तते तर्हि इच्छा आगच्छति। अतः यदि न प्रीतिः वर्तते तर्हि इच्छा कथम् आगच्छति? इच्छा नैव आगच्छति। परन्तु विचारं कर्तुं शक्यते सर्वत्रापि अस्माभिः। अतः जिज्ञासा इत्यत्र जिज्ञासा इति पदस्य विचारे लक्षणा। अतः अथातो ब्रह्म जिज्ञासा कर्तव्या इति वर्तते। अथातो अतः मोक्षाख्यफलसद्भावात् ब्रह्म विषयक विचारः कर्तव्यः इत्यर्थः। ब्रह्म विषयक जिज्ञासा पदस्य विचारे लक्षणा। अतः ब्रह्म विषयक विचारः कर्तव्यः इति प्रथमसूत्रार्थः भवति। एवञ्च अत्र ब्रह्म इति पदं वर्तते। किं तद् ब्रह्म इति प्रथमसूत्रे तत्र भाष्ये ब्रह्म नाम किम् इति विचार्यते। बृहदातिजीवकमलासन शब्दराशिषु इति बृहत् ब्रह्म भवति। ब्रह्म इति जातेः नामधेयं वर्तते, ब्राह्मणजातिः इति। जीवः, जीवस्यापि ब्रह्म इति तत्र तत्र उच्यते।
कमलासनः वर्तते, चतुर्मुखः वर्तते, तस्यापि ब्रह्म इति नामधेयम् अस्ति। जीव जाति बृहज्जीव जाति कमलासन शब्दराशिषु ब्रह्म इत्यस्य वेदः इत्यपि अर्थः वर्तते। एवञ्च अथातो ब्रह्म जिज्ञासा इत्यत्र ब्रह्मणः जिज्ञासा ब्रह्म विषयक विचारः कर्तव्यः इत्युक्ते ब्रह्म इत्यस्य अर्थः कः? किं जीवविचारो वा, चतुर्मुखब्रह्मणः विचारो वा, अथवा वेदस्य विचारो वा, अथवा ब्रह्म शब्दस्य बृहत् ब्रह्म इति वर्तते। बृहन्तो हि अस्मिन् गुणाः ब्रह्म इति उक्तम्। सकलगुणनिधिः वर्तते भगवान् विष्णुः, गोविन्दः श्रीकृष्णः। अतएव श्रीकृष्णस्य विष्णोः ब्रह्म इति उच्यते। बृहत् ब्रह्म जगति बृहत् किं वर्तते? जगति अनोरणीयान् महतो महीयान्, महतः अपि महीयान् कः वर्तते जगति? भगवान् विष्णुरेव। अनोः अनीयः सः महतो महीयश्च, अतः महत् बृहत् कः भवति? विष्णुः भवति। अतः ब्रह्म इति शब्देन विष्णुः स्वीक्रियते, कृष्णः स्वीक्रियते, गोविन्दः स्वीक्रियते। अतः प्रथम अध्याये चत्वारः अध्यायाः सन्ति ब्रह्मसूत्रस्य। चतुर्षु अध्यायेषु प्रथमाध्याये पुनः भगवति ब्रह्मणि अर्थात विष्णु गोविंदे श्रीकृष्णे सकल शब्दानां समन्वयः क्रियते। अतः प्रथमाध्यायस्य नामधेयं किं? समन्वयाध्यायः इति। अनन्तरं द्वितीयाध्याये विरोधाः ये सन्ति, विरोधानां निरासः क्रियते। श्रुतिविरोधः, युक्तिविरोधः, स्मृतिविरोधः इत्यादि ये विरोधाः सम्भवन्ति तेषां विरोधानां निरसनं क्रियते। द्वितीयाध्याये सकलदोषदूरत्वम् उच्यते। ब्रह्मणि यः कोऽपि दोषः नास्ति इति सकलदोषदूरत्वम् उच्यते। तृतीयाध्याये पुनः साधनाध्यायः इति उच्यते। तत्र पुनः मोक्षस्य साधनं किम्? भक्तिज्ञानवैराग्यादिकं यद्यदुच्यते तस्मिन् विषये साधनं यद्वर्तते मोक्षोपाय साधनम् इति तद्विषये तृतीयाध्याये उच्यते। चतुर्थः फलाध्यायः मोक्षस्य स्वरूपं किम्? के मोक्षं प्राप्नुवन्ति? मोक्षस्य जीवः मोक्षं प्रति कथं गच्छति? केन मार्गेण मोक्षं प्रति जीवः गच्छति? इत्यादिकं सर्वमपि चतुर्थे अध्याये विशेषरूपेण निरूप्यते। अतः इदानीं सत्यं ज्ञानमनन्तं ब्रह्म इति मङ्गलाचरणं यत् कृतं तत्रैव आरम्भे प्रथमाध्याये एतदुच्यते। सकलगुणसमन्वयः क्रियते। सत्यत्वं ज्ञानत्वम् अनन्तत्वं कुत्र वर्तते? भगवति वर्तते इति सत्यज्ञान अनन्तादि गुणपरिपूर्णत्वं भगवति प्रतिपाद्यते। अतः मङ्गलाचरणे किमुच्यते? सत्यं ज्ञानमनन्तं ब्रह्म इति प्रतिज्ञा पूर्वमेव प्रतिज्ञा स्वीकृता। ब्रह्म कीदृशं भवति? अस्मन्मते गोविन्दभाष्ये किमुच्यते? गौडीय संप्रदाये ब्रह्म कीदृशं भवति इति चेत् सकलगुणपरिपूर्णः ब्रह्म, सकलगुणपरिपूर्णत्वं ब्रह्मणः लक्षणम्। अतः तदेव आदौ
बहवः शिवः सर्वोत्तमः इति वदन्ति किल इत्यस्य उत्तररूपेण उच्यते रुद्रं समाश्रिताः देवाः रुद्रो ब्रह्माणमाश्रितः ब्रह्मा मामाश्रितो नित्यं नाहं कञ्चिदुपाश्रितः इति भगवान् वदति। अतः सर्वे देवाः रुद्रं समाश्रिताः। सर्वदेवोत्तमः रुद्रः भवति, परन्तु रुद्रः भवतु शिवः भवतु अथवा चतुर्मुखब्रह्मा भवतु सर्वैः स्तुतः कः? साक्षात् विष्णुः नारायणः श्रीकृष्णः इति तदुक्तं शिवादिस्तुतं। शिवादयः अपि भगवन्तं नारायणं स्तुवन्ति इति उच्यते। अनन्तरम् उच्यते अनन्तरं विभुः सः कथमस्ति? सत्यं ज्ञानानन्दं ब्रह्म शिवादिस्तुतं भजद्रूपम् इति उक्तम्। सत्य इत्यस्य अर्थः कः इत्यपि उच्यते। ज्ञानम् इत्यस्य अर्थः कः? अनन्तम् इत्यस्य अर्थः कः? सत्यम् इत्यस्य अर्थः कः? वेदादिषु अयं प्रतिपादितः वेदादि प्रतिपाद्यत्वं वर्तते इति सूक्ष्मरूपेण एकम् अर्थं ब्रूमः। सद्यशब्दस्य शतार्थाः सन्ति। अत्र सूक्ष्मरूपेण वेदादि प्रतिपाद्यत्वं सत्यस्वरूपः अनन्तरं सत्यत्वरूपगुणः वर्तते। अर्थात् सः स्वप्रकाशः वर्तते इत्यर्थः। अनन्तरम् अनन्तं नाम सर्वत्र व्याप्तः भगवान् विष्णुः सर्वव्यापकत्वं वर्तते। वासनात् वासुदेवोऽसि वासितन्ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोस्तुते इत्यत्र सर्वत्रापि भगवान् वसति। सर्वाण्यपि वस्तूनि प्रलयकाले भगवदुदरे वसन्ति। अतः सः वासुदेवः इत्युच्यते। अतः सः अनन्तः सर्वत्र व्याप्तः। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वाणि भूतानि न चाहं तेष्वस्थितः इति भगवान् तदेव भगवद्गीतायां वदति। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना अव्यक्तरूपेण सर्वत्रापि मम व्याप्तिः वर्तते। सर्वत्र अहमस्मि इति सः भगवान् एव वदति। अतः विभु अनन्त इति उक्तम्। अनन्तरं शिवादि देवाः स्तोत्रं कुर्वन्ति। अर्थात् शिवादिभ्यः देवेभ्यः सः उत्तमः इति ज्ञायते। अनन्तरं भजद्रूपम् इति वर्तते। भक्तैः आराध्यरूपं यद्वर्तते तद्वर्तते भगवती। भक्तैः आराध्यं भवति इदं ब्रह्म। अतः भजद्रूपम् इति उक्तम्। अनन्तरं सा गोविन्दम् इति उच्यते। अर्थात् अयं कृष्णः अयं विष्णुः नारायणः जगतः सृष्टिस्थितिलयादिकर्ता वर्तते। सृष्टिस्थितिश्च संहारो नियतिज्ञानमावृतिः बन्धमोक्षावपि ह्याशु श्रुतिसूक्ता हरेः सदा इति सृष्ट्यादि अष्टकर्तृत्वं भगवतः वर्तते इति अत्र सृष्टिस्थिति प्रलयादीनां कर्ता भवति। तथापि अयं भगवान् निर्विकारः वर्तते। तस्मिन् कोऽपि विकारः नास्ति। कुत्र विकारः भवति? प्रकृतौ विकारः भवति। प्रकृतेः अपि अतीतः मायातीतः वर्तते। कः? विष्णुः। अतः सः अत्र गोविन्दम् इत्युच्यते।
अदोषम् इत्युक्तम्। दोषविदूरः भगवान् नारायणः। अतः निर्विकारः मायातीतः सः पुरुषशब्दवाच्यः वर्तते। तादृशगोविन्दं तम् अहम् अचिन्तयन् नमस्यामः इति उच्यते। तस्य नमस्कारं वयं कुर्मः इति गोविन्दभाष्ये षड्गुणैश्वर्यशाली संपूर्णः सः गोविन्दः सकलवेदैः प्रतिपादितः। एवं गोविन्दः इत्यस्य पृथिव्याः धारणं करोति। गोवर्धनपर्वतस्य धारणं कृतवान्। तादृशस्य ब्रह्मणः ब्रह्माणं स्वीकृत्य अहं मम आत्मसमर्पणं करोमि इति उच्यते अत्र। अर्थात् मोक्षेपि सः नियामको वर्तते। अतः तं प्रति अहं नमस्कारं करोमि इति मङ्गलाचरणे गोविन्दभाष्ये एवम् उच्यते। वेदास्तथा स्मृतिगिरो यमचिन्त्य शक्तिं सृष्टिस्थितिप्रलयकारणमामनन्ति तं श्यामसुन्दरम् अविक्रियम् आत्ममुक्तिं सर्वेश्वरं प्रणतिमात्रवशं भजामः। एतदपि उक्तम्। वेदाः चत्वारः वेदाः सन्ति। ऋक्, यजुः, साम तथा अथर्वविति चत्वारः वेदाः। वेदैः सर्वैः अपि सः एव भगवान् स्तुतो वर्तते। स्वयं श्रीकृष्णः वदति वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत् वेदविदेव चाहम् इति 15 अध्याये साक्षात् श्रीकृष्णः एव उक्तवान्। अतः सकलवेद प्रतिपाद्यत्वं वर्तते। वेदास्तथा स्मृतिगिरः यमचिन्त्य शक्तिं भगवती का शक्तिर्वर्तते तस्य शक्तिम् अधिकृत्य न वयं किन्तु किमपि तत्र विवरणं दातुं शक्नुमः न प्रभवामः। अतः अचिन्त्य शक्तिं सृष्टिस्थितिप्रलयकारणम् आमनन्ति। सृष्टेः स्थितेः तथा प्रलयस्य च इदं ब्रह्मकारणं भवति। तं श्यामसुन्दरं सः कः इति चेत् श्यामसुन्दरः। श्यामोऽपि अयम् अत्यन्तं सुन्दरः। अतः श्यामश्चासौ सुन्दरश्च अयं श्यामसुन्दरः वर्तते। श्रीकृष्णः श्यामसुन्दरम् अविक्रियम् आत्ममुक्तिं तस्य विकारः नास्ति, निर्विकारः वर्तते। यथा अस्माकं देहे विकाराः भवन्ति, षड्विकाराः उत्पत्तिः विकासनम् उपचयः इत्यादि षड्विकाराः अस्माकं देहे यथा भवति विकाराः भवन्ति तथा भगवती यः कोऽपि विकारः नास्ति। कुतः नास्ति भगवती विकारः? भगवतस्य देहो नाम ज्ञानानन्दात्मकशरीरः सः भगवान्। ततः तत्र विकारो नास्ति। यदि पाञ्चभौतिकं शरीरं भवति तर्हि एव शरीरे विकाराः समुत्पद्यन्ते। भगवान् पुनः सच्चिदानन्दमयः सत् चित् आनन्दादि गुणस्वरूपमेव भगवतः शरीरम्। अतः तत्र विकाराः न भवन्ति। अतः सः अविक्रियं विकाररहितम् इत्युच्यते। सर्वेश्वरं सर्वेषां देवानाम् अयमेव ईश्वरः। अतः ईश्वरः इत्येव उच्यते। ईशेषु वरः। अतः ईश्वरः सः। ईशेषु वरः श्रेष्ठः। ईशाः बहवः वर्तन्ते। शिवोऽपि ईशः, ब्रह्मापि ईशः, गणेशः ईश गणेशः इति उच्यते। गणानाम् ईशः सः, सोऽपि ईशः। परन्तु ईशेषु यः वरः
सः ईश्वरः। कः? गोविन्दः विष्णुः। सः सर्वेश्वरः। अतः सर्वेषु ईशेषु अयमेव वरः। अतः सर्वेश्वरः। प्रणतिमात्रवशं भजामः। सः किमपेक्षते? अस्माभिः किमपेक्षते सः इति चेत् केवलम् अस्माकं प्रणामं दासभावम् अपेक्षते। सः किमपि अस्माभिः अस्मत्सकाशात् किमपि अपेक्षां नैव करोति। सः मुक्तिं प्रयच्छति, परन्तु तदर्थं भक्तिः अस्माभिः समर्पणीया। दासभावः तेन अपेक्षितः। अत एव उच्यते प्रणतिमात्रवशं भजामः। प्रणतिमात्रेण, नमस्कारमात्रेण, अर्थात् भक्तिपूर्वकनमनमात्रेण अस्माकं वशो गच्छति अयं भगवान् गोविन्दः। अतः तं वयं भजामः। भक्तिपूर्वक नमस्कारादिकं कुर्मः। श्रवणं कीर्तनं विष्णोः, मननं पादसेवनम्, अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति पुंसार्पिता विष्णु भक्तिश्चेन्नवलक्षणा क्रियते भगवति अद्धा तन्मन्ये अधीतमुत्तमम् इति भागवते यदुक्तं तदेव अत्र उच्यते। हरे नमः। श्रीकृष्णार्पणमस्तु।